संस्कृतस्य महत्त्वं किम् अस्ति? कृपया वदतु। किमर्थं सर्वाः श्लोकाः संस्कृतेन वर्तते? ग्रन्थाः अपि संस्कृतेन लिखिताः सन्ति। एतत् सर्वं मम ज्ञातुं जिज्ञासा वर्तते। एतत् समीचीनं प्रश्नः अस्ति यत् सर्वेभ्यं ज्ञातव्यम् अस्ति। एतत् प्राचीनभाषाम् अस्ति यत् सर्वासु भाषासु एतत् जनानि वर्तते एषा भाषा। एतत् देवभाषाम् अस्ति। प्राचीनकाले सर्वे जनाः संस्कृतेन वार्तालापं कृतवन्तः। कदा एतत् आरम्भं जातं? कः च आरम्भं कृतवन्तः? त्वं न जानाति वा? श्रावणे पूर्णिमायाः महर्षि पाणिनिद्वारा आरम्भं जातं। कः सः? महर्षि पाणिनि अष्टाध्यायी रचिता। संस्कृतस्य पिता अपि सः एव। इतोपि किमपि वदतु एतस्य महात्म्यम्। एतस्य महत्म्यं शृणु। उच्चारण माध्यमे स्मृतिशक्ति वर्धते। अन्वेषण क्षेत्रे एतस्य भूमिका गुरुत्वपूर्ण वर्तते। धन्यवादः, भवान् मां सम्यक् ज्ञानं दत्तवान् संस्कृतविषये। Now I will say one slok. I request everyone to repeat after me. Are you ready? Are you ready? भाषासु मुख्य सरस्वती, भाषा सत्य ज्ञान प्रकाशिका, ज्ञान विज्ञान स्मृत, हिताय संस्कृत। धन्यवाद। अध्ययनं स कौशमधिशति। सुप्रभातं सर्वेषां। नमो नमः। मम नाम कौशा। अहं षष्ठवर्गस्य छात्री अस्मि। अध्ययनं शब्द उन्मत्त अर्थ अनियंत्रितरूपे समानार्थी शब्द दृश्यता विलोम शालीनता वाक्य क्रियाकलापे उन्मत्तगतिना भवेत्। धन्यवादः। भवतां दिवसः सुन्दरं भवतु। जीवनस्य सुविचारः क्रियावदिष्यति। सुप्रभातः। अहं प्रिया अस्मि। अष्टम कक्षायां पठामि। अद्य अहं सुविचार वक्तुम् इच्छामि। दिवसे नैव ततः कुर्यात् येन रात्रौ सुखं वशेत्। मीनिंग one should do that work in the daytime so that one can sleep peacefully at night. यथा चिंतन तथा जीवनम means your task decided upcoming future. धन्यवादः। दीनस्य सुविचार भविष्यिका and वंशिका। मम नाम भविष्य। अहम् अष्टम वर्गीय छात्री अस्मि। अद्य अहं सुविचार वदामि। यः सर्वं प्रियं वदति, यस्य कर्म कष्ट पूर्णमासत, यस्य वित्तं लोकहिताय भवति, सः सर्वदा उद्गामी उत्तमपुरुष इति ज्ञायते। The meaning in English: the life of a person whose speech is sweet and whose work is full of hard work and who uses his money for charity is always successful. धन्यवादः। सुप्रभातं सर्वेषाम्। अहं वंशिका 6th ओलम्पियाड्तः आगतः। दिनस्य चिन्तितम्। आदरं दत्त्वा आदरं गृहा। अहं मम विचारं पुनः वदामि। आदरं दत्त्वा आदरं गृहान्। धन्यवादः। नैतिक श्लोक पूजितवतिष्यति। अहं पूजिता अस्मि। अद्य अहं नैतिकश्लोकाः वदामि। श्लोकः: येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः, ते मर्त्यलोके भुवि भारभूत मनुष्यरूपेण मृगश्चरन्ति। Meaning, people who are illiterate are not hardworking, and those who are not having good manners and behavior and are not following dharma are just wait for the earth. Those people are animals in the form of humans. धन्यवादः। भवतां दिवसः शुभं भवतु। सामान्यज्ञान देवानन्द वदिष्यति। सुप्रभातं सर्वेभ्यः। अहं दयानन्द। अद्य अहं केचन प्रश्नान् पृच्छामि। अतः प्रथमप्रश्नः: मनुष्यशरीरे कति अस्थियः सन्ति?
सन्ति मञ्जुषा एकं द्विशतं मञ्जुषा द्वे षट् अधिकं द्विशतं मञ्जुषा त्रीणि पञ्च अधिकं द्विशतं. How many bones does a human body have? Option number 1, 200. Option number 2, 206. Option number 3, 205. सम्यक् उत्तरं मञ्जुषा द्वे षट् अधिकं द्विशतम् अस्ति. The correct option is option number 2, 206. अद्यैव कः उद्योगे लुप्ताः बालकान् अन्वेष्टुम् एम्बर् अलर्ट्स् प्रारम्भं कर्तुं घोषितवान्. मञ्जुषा एकं माइक्रोसॉफ्ट, मञ्जुषा द्वे गूगल, मञ्जुषा त्रीणि मेटा. Which company recently announced to launch Amber Alerts to find missing children? Option number 1, Microsoft. Option number 2, Google. Option number 3, Meta. सम्यक् उत्तरं मञ्जुषा त्रीणि मेटा अस्ति. The correct option is option number 3, Meta. पादपस्य कः भागः प्रकाशसंश्लेषणं करोति? मञ्जुषा एकं पत्राणि, मञ्जुषा द्वे वल्कला, मञ्जुषा त्रीणि मूलम्. Which part of the plant conducts photosynthesis? Option number 1, leaf. Option number 2, stem. Option number 3, roots. सम्यक् उत्तरं मञ्जुषा एकं पत्राणि अस्ति. The correct option is option number 1, leaf. कदा पाणिनि संस्कृतव्याकरणं रचितवान्? मञ्जुषा एकं श्रावणपूर्णिमायां, मञ्जुषा द्वे माघशुक्लद्वादशी, मञ्जुषा त्रीणि वैशाखशुक्लसप्तमी. Which day did Panini started Sanskrit grammar? Option number 1, Shravan Paunami. Option number 2, Madha Shukla Dvadasi. Option number 3, Vaishakha Shukla Saptami. सम्यक् उत्तरं मञ्जुषा एकं श्रावणपूर्णिमायाम् अस्ति. The correct option is option number 1, Shravan Paunami. कः अष्टाध्यायी रचितवान्? मञ्जुषा एकं कालिदास, मञ्जुषा द्वे पाणिनि, मञ्जुषा त्रीणि आदिशङ्कराचार्य. Who wrote Ashtadhyayi? Option number 1, Kalidas. Option number 2, Panini. Option number 3, Adi Shankaracharya. सम्यक् उत्तरं मञ्जुषा द्वे पाणिनि अस्ति. The correct option is option number 2, Panini. धन्यवादः. आश्चर्यजनकं तथा विभा वदिष्यति. अहं विभा अस्मि. 8मी वर्गे पठामि. अद्य अहम् आश्चर्यजनकं तथ्यं विषये कञ्चित् वक्तुम् इच्छामि. आश्चर्यजनकं विषये एकं संस्कृतभाषा सर्वभाषाणां जननी इति अंग्रेज न्यायाधीश सर विलियम जेम्सन उक्तवन्तः. In English, this means Sanskrit is the mother of all languages. This is said by Sir William Jameson, who was the judge of Kolkata High Court during British period. आश्चर्यजनकं तथ्यं द्वे. संस्कृते कवि श्री वेंकटराव स्वकाव्ये राघवे आदव्यां रचितवन्तः. यत् वयं वामतः पठामः चेत् एतत् रामकथा भवति, दक्षिणतः पठामः चेत् कृष्णकथा भवति. This means in English, Sri Venkatarao, a Sanskrit poet, wrote a poem named Raghava Adhavyam. It is written like, if we read from left to right, it is a story of Sri Ram, and when we read it from right to left, it is a story of Sri Krishna. आश्चर्यजनकं तथ्यं त्रीणि. एतत् भाषा प्राचीनपि AI एव नासाक्षेत्रे एतस्य उपयोगिता भवति. एतत् वैज्ञानिकः रिक् ब्रिग्स् अवदत्. In English, this means Sanskrit is one of the most oldest languages. But still, a scientist of NASA named Rick Briggs told that Sanskrit is the most suitable language for AI and natural language. आश्चर्यजनकं तथ्यं चत्वारि. षष्टिसहस्राणि पाण्डुलिपि उपरि नासा अन्वेषणं करोति. In English, this means NASA is researching on more than 60,000 ancient Sanskrit manuscripts. धन्यवादः भवतां संस्कृतं शुभं भवतु. संवाद दिव्यश्री वदिष्यति. सुप्रभातं सर्वेभ्यः. मम नाम दिव्याः अस्ति.
अस्ति। आवां नवमं कक्षायां पठावः। अद्य अहं वार्तां वदामः। Today's news. अन्तर्राष्ट्रीय वार्ता। International news. जार्जिया देशे अमेरिका सेनास्थानके 5 सैनिकाः गोलिकाभिः मरिताः। शूटरः गृहतः लॉकडाउन कृतः। 5 soldiers shot at US Army base camp in Georgia. Shooter arrested, lockdown lifted. राष्ट्रीय वार्ता। National news. कर्णाटकदेशे परिवहन कर्मचारिणः हड़तालं प्रारभन्ते इति कारणेन बस् सेवासु अद्यातः यात्रिकाः अटन्ति। Bus services hit as transport workers begin strike across Karnataka. Passengers stranded. उत्तर प्रदेशस्य 13 जिल्लेषु जलप्रलयः। प्रयागराज काशी क्षेत्रेषु गृहाणि डूबन्तः दृश्यन्ति। 13 districts in Prayagraj, Kashi areas of Uttar Pradesh, houses seen drowning. क्रीडा वार्ता। Sports news. US ओपन एकविजेताः 2025 तमे वर्षे $500 लक्षं प्रति अभिलेखः प्राप्तुं शक्नुवन्। US Open singles champions to get a record $5 million in 2025. प्रतियोगिताः स्थले अग्निप्रकोपस्य अनन्तरं चेन्नई ग्रैंड मास्टर्स स्थगितम्। Chennai Grandmasters postponed after fire incident at tournament's venue. मौसमस्य प्रतिवेदनम्। Weather report. तापमानः 23 डिग्री C। Temperature 23 degrees Celsius. अतीव मेघयुक्तः। Weather very cloudy. वर्षायाः सम्भावना 50%। Chance of rain 85%. वायुवेगः 13 किमी प्रति घंटा। Wind speed 13 km/h. आर्द्रता 63%। Humidity 83%. धन्यवादः। अधुना एक संस्कृतं संगीतं सान्वित परिवेशति। मृदुपिच चन्दनमस्मिन् देशे ग्रामो ग्रामः सिद्धवनं यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालः सर्वे श्रीरामा बालः सर्वे श्रीरामा हरिमन्दिरमिदमखिल शरीरं धनशक्ति जनसेवायै यत्र च क्रीडा एव न राजा यत्र च क्रीडा एव न राजा धेनुर्माता परमशिवा धेनुर्माता परमशिवा नित्यं प्रातः शिवगुणगानं नित्यं प्रातः शिवगुणगानं दीपनुतिक्करु शत्रुपरा यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालः सर्वे श्रीरामा बालः सर्वे श्रीरामा भाग्यविदायिनि जार्जितकर्म यत्र श्रमा श्रियमर्जयति त्यागदनानां तपोनिधीनां त्यागदनानां तपोनिधीनां गातां गायति कविवाणी गातां गायति कविवाणी नित्यं प्रातः शिवगुणगानं नित्यं प्रातः शिवगुणगानं दीपनुतिक्कलु शत्रुपरा यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालः सर्वे श्रीरामा बालः सर्वे श्रीरामा यत्र हि नैव स्वदेहविमोह युद्धरतानां वीराणां यत्र हि कृषका कार्यरता सन्ति यत्र हि कृषका कार्यरता
नाशन् पश्यति जीवनसाफल्यं पश्यति जीवनसाफल्यं जीवनलक्ष्यं न हि धनपदवी जीवनलक्ष्यं न हि धनपदवी यत्र च पदसेवा यत्र च बाला देवी स्वरूपा यत्र च बाला देवी स्वरूपा बालः सर्वे श्रीरामा बालः सर्वे श्रीरामा धन्यवादः उपाध्यापक भाषणम वाइस प्रिंसिपल्स अनाउंसमेंट Good morning, children. First, I congratulate all the children.